नमस्कारः। मम नाम लक्ष्मीः। अहं 10 संस्कृतसम्भाषणाशिबिरस्य छात्रा अस्मि। आगच्छन्तु, संख्यानां लिङ्गभेदानि पठामः। इदानीम् एकं पश्यामः। एकं पुंलिङ्गपदानि पश्यामः। एकः बालकः, एकः पुरुषः, एकः सैनिकः, एकः वैद्यः। स्त्रीलिङ्गपदानि पश्यामः। एका बालिका, एका महिला, एका कर्तरी, एका अङ्कनी। नपुंसकलिङ्गपदानि पश्यामः। एकं पुष्पम्, एकं फलम्, एकं जलम्, एकं पर्णम्। इदानीं द्वे पश्यामः पुंलिङ्गपदानि। बालकद्वयं, पुरुषद्वयं, सैनिकद्वयं, वैद्यद्वयं। स्त्रीलिङ्गपदानि पश्यामः। बालिकाद्वयं, महिलाद्वयं, कर्तरीद्वयं, अङ्कनीद्वयं। नपुंसकलिङ्गपदानि पश्यामः। पुष्पद्वयं, फलद्वयं, जलद्वयं, पर्णद्वयम्। इदानीं त्रीणि पश्यामः पुंलिङ्गपदानि। त्रयः बालकाः, त्रयः पुरुषाः, त्रयः सैनिकाः, त्रयः वैद्याः। स्त्रीलिङ्गपदानि पश्यामः। तिस्रः बालिकाः, तिस्रः महिलाः, तिस्रः कर्तर्यः, तिस्रः अङ्कन्यः। नपुंसकलिङ्गपदानि पश्यामः। त्रीणि पुष्पाणि, त्रीणि फलानि, त्रीणि जलानि, त्रीणि पर्णानि। इदानीं चत्वारि पश्यामः पुंलिङ्गपदानि। चत्वारः बालकाः, चत्वारः पुरुषाः, चत्वारः सैनिकाः, चत्वारः वैद्याः। स्त्रीलिङ्गपदानि पश्यामः। चतस्रः बालिकाः, चतस्रः महिलाः, चतस्रः कर्तर्यः, चतस्रः अङ्कन्यः। चत्वारि पुष्पाणि, चत्वारि फलानि, चत्वारि जलानि, चत्वारि पर्णानि। इदानीं पञ्च पश्यामः। पञ्च बालकाः, पञ्च पुरुषाः, पञ्च सैनिकाः, पञ्च वैद्याः। स्त्रीलिङ्गपदानि पश्यामः। पञ्च बालिकाः, पञ्च महिलाः, पञ्च कर्तर्यः, पञ्च अङ्कन्यः। नपुंसकलिङ्गपदानि पश्यामः। पञ्च पुष्पाणि, पञ्च फलानि, पञ्च जलानि, पञ्च पर्णानि। इदानीं षट् पश्यामः। षट् पुंलिङ्गपदानि पश्यामः। षट् बालकाः, षट् पुरुषाः, षट् सैनिकाः, षट् वैद्याः। स्त्रीलिङ्गपदानि पश्यामः। षट् बालिकाः, षट् महिलाः, षट् कर्तर्यः, षट् अङ्कन्यः। नपुंसकलिङ्गपदानि पश्यामः। षट् पुष्पाणि, षट् फलानि, षट् जलानि, षट् पर्णानि। इदानीं सप्त पश्यामः पुंलिङ्गपदानि। सप्त बालकाः, सप्त पुरुषाः, सप्त सैनिकाः, सप्त वैद्याः। स्त्रीलिङ्गपदानि पश्यामः। सप्त बालिकाः, सप्त महिलाः, सप्त कर्तर्यः, सप्त अङ्कन्यः। नपुंसकलिङ्गपदानि पश्यामः। सप्त पुष्पाणि, सप्त फलानि, सप्त जलानि, सप्त पर्णानि। इदानीम् अष्ट पश्यामः पुंलिङ्गपदानि। अष्ट बालकाः, अष्ट पुरुषाः, अष्ट सैनिकाः, अष्ट वैद्याः। स्त्रीलिङ्गपदानि पश्यामः। अष्ट बालिकाः, अष्ट महिलाः, अष्ट कर्तर्यः,
अष्ट अंकन्यः। नपुंसकलिङ्गपदानि पश्यामः। अष्टपुष्पाणि, अष्टफलानि, अष्टजलानि, अष्टपर्णानि। इदानीं नव पश्यामः। पुंलिङ्गपदानि नव पश्यामः। नव बालकाः, नव पुरुषाः, नव वैद्याः, नव सैनिकाः। स्त्रीलिङ्गपदानि पश्यामः। नव बालिकाः, नव महिलाः, नव कर्तर्यः, नव अंकन्यः। नपुंसकलिङ्गपदानि पश्यामः। नव पुष्पाणि, नव फलानि, नव जलानि, नव पर्णानि। इदानीं दश पश्यामः। पुंलिङ्गपदानि। दश बालकाः, दश पुरुषाः, दश सैनिकाः, दश वैद्याः। स्त्रीलिङ्गपदानि पश्यामः। दश बालिकाः, दश महिलाः, दश कर्तर्यः, दश अंकन्यः। नपुंसकलिङ्गपदानि पश्यामः। दश पुष्पाणि, दश फलानि, दश जलानि, दश पर्णानि इत्यादयः। धन्यवादः।